यजुर्वेदसंहिता अथ षट्त्रिंशोऽध्यायः। ॐ ऋचं वाचं प्रपद्ये मनोयजः प्रपद्ये सामप्राणं प्रपद्ये चक्षुः श्रोत्रं प्रपद्ये वागोजस्सहौजो मयि प्राणापानौ। ॐ यन्मे छिद्रं चक्षुषो हृदयस्य मनसो वातितृण्णं बृहस्पतिर्मे तद्दधातु। शन्नो भवतु भुवनस्य यस्पतिः। ॐ भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ कयानश्चित्र आभुवदूती सदा वृधः सखा कयाशचिष्ठयावृता। ॐ कस्त्वा सत्यो मदानामहिष्ठो मत्सदन्धसः दृढाचिदारुजेवसु। ॐ अभीषुणः सखीनामविता जरितॄणां शतं भवास्यूतिभिः। ॐ कया त्वं न ऊत्याभिप्रमन्दसे वृषन् कया स्तोतृभ्य आभर। ॐ इन्द्रो विश्वस्य राजति शन्नो अस्तु द्विपदेशं चतुष्पदे। ॐ शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः। ॐ शन्नो वातः पवतां शन्नस्तपतु सूर्यः शन्नः कनिक्रदद्देवः पर्जन्यो अभिवर्षतु। ॐ अहानिशं भवन्तु नः शं रात्रिः प्रतिधीयतां शन्न इन्द्राग्नी भवतामवोभिः शन्न इन्द्रावरुणा रातहव्या शन्न इन्द्रापूषणा वाजसा तौषमिन्द्रा सोमा सुविताय शंयोः। ॐ शन्नो देवीरभिष्टया आपो भवन्तु पीतये शंयोरभिस्रवन्तु नः। ॐ स्योना पृथिविनो भवानृक्षरा निवेशनि यच्छानः शर्म सप्रधाः। ॐ आपोहिष्ठामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे। ॐ यो वः शिवतमो रसस्तस्या भाजयते हनः उशतीरिव मातरः। ॐ तस्मा अरङ्गमामवो यस्य क्षयाय जिन्वथ आपो जनयथा च नः। ॐ द्यौः शान्तिरन्तरिक्षं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि। ॐ धृते दृंहमामित्रस्य मा चक्षुषा सर्वाणि भूतानि समीक्षन्ताम् मित्रस्याहं चक्षुषा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुषा समीक्षामहे। ॐ धृते दृंहमा ज्योक्ते सन्दृशि जीव्यासं ज्योक्ते सन्दृशि जीव्यासम्। ॐ नमस्ते हरसे शोचिषे नमस्ते अस्त्वच्चिषे अन्यास्ते अस्मत्तपन्तु हेतयः पावको अस्मभ्यं शिवो भव। ॐ
नमस्ते अस्तु विद्युते नमस्ते स्तनयित्नवे नमस्ते भगवन्नस्तु यत्तः स्वः समीहसे ॐ यतो यतः समीहसे ततो नो अभयं कुरु शन्नः कुरु प्रजाभ्यो भयं नः पशुभ्यः ॐ सुमित्रियान आपवोषधयः सन्तु दुर्मित्रियाः तस्मै सन्तु योऽस्मान् द्वेष्टियं च वयं द्विष्मः ॐ तच्चक्षुर्देवहितं पुरस्ताच्छुक्रमुच्चरत् पश्येम शरदशतं जीवेम शरदशतं शृणुयाम शरदशतं प्रब्रवाम शरदशतमदीनाः स्याम शरदशतं भूयश्च शरदशतात् इति 36 यजुर्वेदसंहिता।